श्री कुलदेवी संकटरक्षा स्तोत्रम्। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसंकटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवी त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसंकटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवी त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसंकटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवी त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवी त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवी त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवि त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवि त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवि त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी। सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः। भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो। त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं। कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये। कुलदेवी त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः। निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः। त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं। तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं। भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी। सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः। भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो। त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं। कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये। कुलदेवी त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः। निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः। त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं। तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं। भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी। सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः। भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो। त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं। कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये। कुलदेवी त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः। निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः। त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः। भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवी त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः। भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवी त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः। भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवि त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवि त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवि त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं। मातः कुलनिवासिनी सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः। भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवि त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः। भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवि त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः। भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवि त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः। त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवी त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। कुलदेवी नमस्तुभ्यं मातः कुलनिवासिनी सर्वसङ्कटहर्त्री त्वं पाहि मां शरणागतं। कुलसंरक्षणे देवी त्वमेव परमां गतिः भयशोकविनाशाय प्रसन्ना भव सर्वदा। अज्ञानान्धकारेण भ्रान्तं कुलमिदं प्रभो त्वमेव दीपरूपेण मार्गं दर्शय सुव्रते। आगन्तुकभयः क्लान्तं दुःखसन्तप्तमानसं कृपादृष्ट्या निरीक्षस्व रक्ष मां कुलनन्दिनी। दुष्टबाधाविनाशाय पापोपद्रवशान्तये कुलदेवी त्वया नित्यं रक्षितं भवतादिदं। गृहद्वारेषु तिष्ठन्तो त्वदीयाः करुणागुणाः निवर्तन्तां च सर्वेऽपि उपद्रवाः शनैः शनैः। बालवृद्धस्त्रियः सर्वे ये चान्ये कुलवासिनः त्वत्पादछायया नित्यं सुरक्षिता भवः सदा। यत्र यत्र कुलं देवी गच्छत्याशाभिरन्वितं तत्र तत्र त्वमेव स्याः रक्षाकवचरूपिणी। नाहं जानामि तत्त्वेन स्तुतिं स्तोत्रं च शोभनं भक्त्या समर्पयाम्येतत् रक्ष मां कुलदेवते। श्रीकुलदेवी सङ्कटरक्षा स्तोत्रं श्रीकुलदेव्यार्पणमस्तु।